ॐ नित्यागतानन्तनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमा शक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचना भद्रकाली कराली च महाकाली तिलोत्तमा काली करालवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजयिनी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मीः क्रियालक्ष्मीर्मोक्षलक्ष्मीः प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमा देवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली मा पञ्चिका वाग्मी हविः प्रत्यधिदेवता देवमाता सुरेशाना देवगर्भाम्बिका धृतिः सङ्ख्या जातिः क्रियाशक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता।